श्री महालक्ष्मी पंचरत्न श्री गणेशाय नमः पद्मा पद्मनिभे क्षण सुनयना कोला सुरोच्छेदिनी कृष्णा कारुणिका प्रसन्न वदना विष्णु प्रिया रुक्मिणी लक्ष्मी साहरी हेति मंडित करा नानाविधास्त्रैर्युता कल्याणं सततं ददातु जननी सा सर्वसम्पत्करी माता सा प्रथमा नितान्तगहना आद्या शिवा प्रकृतिः प्रियनन्दिनी सुललिता देवी सुरेन्द्रार्चिता श्रीपीठे चिरसुस्थिता च सुभगा सा भावुकाभाविनी अज्ञानाघमलं घुनोतु सकलं निःशेषपापहा सौभाग्याङ्कनमण्डितं च निटिलं सौभाग्यसूत्रं शुभम् हस्ते हे मगदा सुवर्णमुकुटं वक्षः स्थले कौस्तुभः नानाभूषणपुष्पहारसहिता रक्ताम्बरालं कृता सा मां पातु नितान्तचारुवदना लक्ष्मीः सदा चाम्बिका देवी मोक्षकरी सदाशुभहरी माङ्गल्यदानेश्वरी तारक्षारूढमहेश्वरी हरिमया वैकुण्ठधामस्थिता दारिद्रान्तकरी सदाशुभकरी कोलापुरादीश्वरी सा मां पातु महेश्वरी शिवकरी सर्वेश्वरी वैष्णवी नानादैत्यविनाशिनी भगवती देवी कृपासागरी शक्तिस्थानमहालया गुणमया कालेश्वरी भैरवी मन्त्राधीनसुरेश्वरी त्रिनयना भक्तिप्रिया श्रीकरी देवी मे सुखमात नोतु परमा पद्मालया पद्मजा नारायणी जगन्मातः सर्वैश्वर्यप्रदायिनी प्रणतोऽस्मि महाशक्ते वरदा भव